पुण्डरीकाक्षं सर्वयभेन्द्रः स्तुतिः पुण्डरीकाक्ष गुणातुमामः मनसो जातक्षोः सूरजो अजायत श्रोत्राद्वायुष प्राणश मुखार्दग्नि अजायत दीपो ज्योति परम ब्रह्मा दीपो ज्योति जनार्दना दीपो हस्मे भावं पूजा दीपो नमोस्तुते साक्षी दिव्योतिकाय नमो नमः हरिः ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति न सारक्षो स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वा मारुतः वृष्णिमातरः शुभञ्जवान् विदधेखो जगमायः अग्निजिह्वा मानवः सौरचक्षसो विश्वे नो देव अवसागमन्निह भद्रं कर्णभिः शृणुयाम देवा भद्रं पश्येम क्षविर्जजद्राः शिरैरङ्ग शुश्रुवाकुशन् विर्वसे महिदेवहितं जदायुः शतमिन्नो शरदो अन्तिदेवा चतुरा नक्षत्रा जरस तनूनाम पुत्रासो चतुरविदर भवन्ति मानो मध्यारे रेखतायुर्गन्तो आदितिर्धौरादितिरन्तरिक्षमादितिर्मात् सविता सपुत्रः विश्वे देव आदितिः पञ्चजना आदितिर्जातमादितिर्जनित्वं माधौः शान्तिः पृथिवी शान्तिरावः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वज्ञ शान्तिः शान्तिरेव शान्तिः शान्तिरेधि शान्तिर्भवतु।